రెండు మూడు ఉన్నాయి కదా చిన్న ఏమైతున్నావు ఒకటి పోతున్నావా లేదా అదే డోంట్ నెగ్లెక్ట్ చిన్నమ్మ बोलेंगे बोलेगा मित्रश्चं वरुणः शन्नो भवद्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुक्रमः नमो ब्रह्मणे नमस्ते वायोतमेव प्रत्यक्षं ब्रह्मासि तमेव प्रत्यक्षं ब्रह्म वदिष्यामि कृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतो तद्भक्तारमवतो अवतु मामवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षुनेत्राः स्थिरैरङ्गैः तुष्टुभागं स्तनोभिः विषेम देवैतं यदायुः सत्ति इन्द्र वृद्धाश्रवाग्न पूजा विश्ववेदाः सत्तिनस्तार्क्ष्यो अरिष्टनेमिः सत्ति नो बृहस्पतिर्दधातु शन्नो मित्रश्चं वरुणः शन्नो भवद्वर्यमा शन्न इन्द्र बृहस्पतिः शन्नो विष्णुक्रमः नमो ब्रह्मणे नमस्ते वायोतमेव प्रत्यक्षं ब्रह्मासि तमेव प्रत्यक्षं ब्रह्म वदिष्यामि कृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतो तद्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य परमहेश्वरः ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षनेत्राः स्थिरैरङ्गैः तुष्टुभागं स्तनोभिः विषेम देवैतं यदायुः स्वस्ति न इन्द्रो वृद्धाश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु सहस्रजीरुषा पुरुषः सहस्राक्ष सहस्रपाद तभूमिं विश्वतो वृत्वा अत्यधिष्ठदशाङ्कुलं पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यं यामृतं दिवि त्रिपादोर्धौ दयित् पुरुषः पादो अस्येह बभात् पुनः ततो विश्वं विक्रामतो साचना नशने अभि तस्मात् विराट जायता विराजो अधिपूरुषः स जायित्वा शरद्धविः सप्तास्यातन्वरितयः सप्ता समिधा कृताः देवाय यज्ञं तन्वानाः अबध्वन् पुरुषं भजं तयज्ञं बर्हिषे प्रोक्षन् पुरुषं जातमतो वस्ताकुचक्रे वा यव्यान आरण्यां घ्राम्या चये तस्मात् यज्ञा सर्वहुतः रुजसामानि जग्निरे छन्दागुंसि जग्निरे तस्मात् यजस्तस्मात् जायतमन्तरे कलियुगे प्रतापादि जम्भादीपे वर्तवर्ये व्रतकण्डे महामेरोः दक्षिणे पार्श्वमद्गोदावर्याः दक्षिणे तीरे भोराजदीशे रामक्षेत्रदीशे भरते शालिवान् गाते वर्तमान काले व्यवहारिके चान्द्रमानेन प्रभवादित्यं वस्त्राणां मध्ये इदानीं मङ्गलकरः शोभकृतना भवस्क्य नन्दिवाहन गोत्रोद्भवस्क्य जमानस्य नामधेयस्क्य जीवन रेड्डी नामधेयस्क्य धनुपत्नी नाम्यः अहल्या नाम्यः सह कुटुम्बानां क्षेमस्तिरस्तु श्री कोदण्डसीता रामचन्द्र स्वामी कृपाकटाक्ष फलसिद्धिरस्तु ॐ सहस्रजीरुषा पुरुषः सहस्राक्ष सहस्रपात सभूमिं विश्वतो वृत्वा अत्यधिष्ठदशद्भूतं यच्च भव्यम् उतामृतत्वशेषाणः यदन्नेनाधिरोहति एतावानस्य महिमा अधोऽध्यायागुष्ठभूतनेन्द्राय महनीयगुणात्मने चक्रवर्ती तनूजाय सार्वभौमाय मङ्गलम् वेदवेदान्तवेद्याय वेदश्यामलमूर्तये पुंसमोहनरूपाय पुण्यश्लोकाय मङ्गलम् ओम श्री सीता रामचंद्र स्वामी देवताये नमो नमः आनन्दमङ्गल नीराजनं समर्पयामि नमस्करोमि కొంచెం సైడ్ మాట్లాడనా ఓం జోపాం పుష్ప
पुष्पं वेद पुष्पवान् प्रजावान् पशुवान् भवति चन्द्रमा अपां पुष्पं पुष्पवान् प्रजावान् पशुवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति ॐ पल्लाण्डु पल्लाण्डु पल्लायिरत्ताण्डु फलकोटि नूरायिरम्म मुन्सेवडियगि तिरुक्काप्पो आडियो मोडुन्नोडुं बिरिविन्द्रि आयिरं पल्लाण्डु गुरुमुखमनदित्य प्राह वेदान् शेषान् नरपति परिक्लुप्तं शुल्कमादातु कामः तडमदेश श्रीवल्लिपुत्तुरन्नोरगल्ल यदेन्द्रिय आयुषेवेन्द्रियै प्रतिष्ठति श्री कोदण्ड सीतारामचन्द्र स्वामी फलसिद्धिरस्तु राजकीयरङ्गेन उन्नतस्थायि प्राप्तिरस्तु तथास्तु श्री कोदण्ड सीतारामचन्द्र स्वामी पादोदकं पावनं शुभं सीतारामचन्द्र स्वामी पादोदकं पावनं शुभम् ओम अकाल मृत्युहरणं सर्वभाव निवारणं श्री कोदण्ड सीतारामचन्द्र स्वामी पादोदकं पावनं शुभम् ओम अकाल मृत्युहरणं सर्वभाव निवारणं श्री कोदण्ड सीतारामचन्द्र स्वामी श्री कोदण्ड सीतारामचन्द्र स्वामी पादोदकं पावनं शुभम् अकाल मृत्युहरणं सर्वभाव निवारणं श्री कोदण्ड सोमो वा एतस्य राज्यमादत्तेयो राजानं राज्यो वासो मे नेते देवस्व కళ్యాణ బాగా చేయాలి అందరి సహకారం తీసుకుని